श्रीमद्भगवद्गीते दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाभागो शृणु मे परमं वचः यद्देकं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुरगणाः प्रभवं न मकर्षयः अहमादिर्गिदेवानां मकर्षीणां च सर्वजः यो मामजमनादि च वेति लोकमहेश्वरम् अशम्मूढशमद्येषु सर्वभावै प्रमुच्यते बुद्धिज्ञानम् अशम्मोगः क्षमा सत्यं तमच्चमः सुखं दुःखं भवो भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यचक भवन्ति भावा भूतानां मत्त एव पृथक्विताः मकर्षय शब्दपूर्वो चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजाः एतां विभूतियोगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मद्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा मो बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ते च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं तथामि बुद्धियोगं तं येन मामुपयान्ति मे तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाचयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विपुम् आगुस्त्वां ऋषयः सर्वे देवर्षे नारदस्तथा अशितो देवलो व्यासः स्वयं चैव प्रवेशि मे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव न गीते भगवन् व्यक्तं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावनभूते च देवदेव जगद्पदे वक्तुमर्हस्य शेषेण दिव्या हि आत्मविभूतयः याभिर्विभूतिर्लोकान् इमां स्वं व्याप्ततिष्ठसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिदीर्घे शृण्वतो नास्ति मे मृतं। श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्या हि आत्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा कुटाके च सर्वभूता च यस्थितः अहमादित्यमद्यं च भूतानामन्त एव च आदित्यानामकं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामंशे नक्षत्राणामहं चचे वेदानां स्वयमवेदोऽस्मि देवानामस्मि नामस्मि वाशवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्वेषो यक्षरक्षसां वशूनां भावकच्चास्मि मेरुशिखरिणामकं पुरोदशां च मुख्यं मा विद्धि पार्थ बृहस्पतिं सेनानीनामकं स्कन्दक सरसामस्मि शाकरक मकर्षीणां भृकुरकं गिरामस्म्येकमक्षरं